प्रधानमंत्री अद्य प्रातःकाले कोचीन शिपयार्ड इत्येतस्मिन् स्थले स्वदेशी विमानवाहकपोतम् INS विक्रांत इत्येतं राष्ट्राय समर्पयिष्यति। 20,000,000,000 धनराशिना निर्मितं विक्रान्तः अत्याधुनिकविशेषताभिः समन्वितः अस्ति। प्रधानमंत्री नूतन नौसेना ध्वजस्य अपि अनावरणं करिष्यति। प्रधानमंत्री नरेंद्र मोदी अद्य मंगलोराय 8,30,000,000,000 विकासपरियोजनानाम् उपहारं प्रदास्यति। प्रधानमंत्री कुलाई मत्स्य नौकापत्तनस्य विकासार्थम् आधारशिलामपि स्थापयिष्यति। दिल्ल्याः उपराज्यपालेन विनय कुमार सक्सेना इत्येतेन केजरीवाल प्रशासनम् आलोचितम्। उक्तं यत् एक्साइज अर्थात् उत्पादन सम्बन्धि नीतिषु विसङ्गतिं प्रदर्श्य तेन दिल्ल्याः जनानां कृते स्वकर्तव्यस्य पालनं कृतम्। उक्तं च यत् अन्वेषणस्य प्रशंसनस्य अनन्तरं केजरीवाल प्रशासनेन उत्पादन सम्बन्धि नीतिः स्थगिता। अन्ताराष्ट्रीय वार्तासु संयुक्त राष्ट्र विशेषज्ञानाम् एकेन दलेन यूक्रेनस्य ज़ापोरिज़िया परमाणु संयन्त्रस्य निरीक्षणं कृतम्। यूक्रेनस्य राष्ट्रपतिः ज़ेलेन्स्की IAEA इत्येतस्य अभियानस्य प्रशंसां कृतवान्। तत्रैव रूसस्य विदेशमन्त्री सर्गेई लावरोव इत्येषः उक्तवान् यत् परमाणु संयन्त्रस्य सुरक्षित सञ्चालनार्थं मॉस्को कार्यरतः अस्ति। क्रीडा वार्तासु एशिया कप प्रतिस्पर्धा मालिकातः बांग्लादेशः बहिर्भूतः। श्रीलंका दलेन पराजितम्। अद्य हांगकांग पाकिस्तान दलयोः मध्ये द्वन्द्वं भविष्यति। अपि च देशस्य प्रमुख बैडमिंटन क्रीडकः HS प्रणोयः अद्य जापान ओपन प्रतिस्पर्धा मालिकायाः उपान्त्यचक्रे क्रीडिष्यते। चीन देशस्य ताइपे के चाउ तिएन चेन इत्येतेन सह भविष्यति द्वन्द्वम्। अभिवादये, अहमस्मि ऋचा। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। स्वदेशे निर्मितम् आद्यं विमानवाहकम् INS विक्रान्तम् अद्य औपचारिकरूपेण नौसेनायां सम्मिलितुं सज्जमस्ति। एषः देशस्य ऐतिहासिकः दिवसः भविष्यति, यत्र एषः अवसरः देशे आत्मनिर्भर रक्षाक्षेत्रस्य अभियानं नूतनासु ऊर्ध्वतासु नेति। तत्रैव अधुना भारतं 5-6 देशेषु सम्मिलितमस्ति, ये विमानवाहकानां निर्माणं कुर्वन्ति। अद्य कोच्याम् आयोजिते एकस्मिन् कार्यक्रमे INS विक्रान्तं नौसेनायां सम्मिलितं क्रियते। अस्मिन् कार्यक्रमे प्रधानमन्त्री नरेंद्र मोदी अपि भविष्यति। एतत् स्वतः स्वावलम्बी भारतस्य जीवन्तम् उदाहरणमस्ति। प्रायः 20,000,000,000 व्ययेन निर्मितं विमानवाहकं गतमासे समुद्रपरीक्षणस्य चतुर्थम् अन्तिमचरणं सफलतया सम्पन्नम्। विक्रान्तस्य अनन्तरं भारते 2 विमानवाहकौ भविष्यतः। INS विक्रमादित्यः पूर्वमेव सेवायां वर्तते, अधुना INS विक्रान्तमपि। प्रधानमन्त्री नरेंद्र मोदी कर्णाटकस्य दक्षिण कन्नड जनपदे मंगलौरे नैकासां विकासपरियोजनानाम् आधारशिलां स्थापयिष्यति। प्रधानमंत्री मंगलौरे 8,30,000,000,000 यान्त्रिकीकरण औद्योगिकीकरण परियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति। प्रधानमंत्री नवमंगलौर पत्तन प्राधिकरणद्वारा सञ्चालितानां सामग्रीधारकाणां प्रबन्धनस्य उद्देश्यम् आलक्ष्य यान्त्रिकीकरणार्थं 80,200 कोटि रूप्यकाणां परियोजनानाम् उद्घाटनं करिष्यति। यान्त्रिकीकरणेन रोहणाग्रं प्रभावी भविष्यति। ध्यानास्पदं तथ्यमिदं यत् एतस्याः परियोजनायाः प्रथमचरणं पूर्वम् अभवत्। प्रधानमंत्री नौकापत्तनद्वारा सञ्चालित 1,000 कोटि रूप्यकाणां 5 परियोजनानां शिलान्यासं च करिष्यति। प्रधानमंत्री कुलाई इत्येतस्मिन् स्थले मत्स्य नौकापत्तनस्य विकासार्थम् आधारशिलामपि स्थापयिष्यति। BS-6 इति उन्नयन परियोजनायाः अपि उद्घाटनं भविष्यति। BS-6 इति उन्नयन परियोजनाय 30,800 कोटि रूप्यकाणाम् अस्ति।
रक्षाक्षेत्रे स्वदेशीकरणस्य आदर्शः अस्ति अल्पभारविमानं तेजस् इति। साम्प्रतं मन्त्रिमण्डलस्य सुरक्षा प्रकरणानां समित्या अस्य विमानस्य अत्यधिकप्रभावी संस्करणस्य विकासार्थम् अनुमतिः प्रदत्ता। मन्त्रिमण्डलस्य सुरक्षा प्रकरणानां समितेः निर्णयमालक्ष्य वायुसेनायाः प्रमुखेन एयर चीफ मार्शल विवेक राम चौधरी इत्येतेन उक्तं यत् अनेन निर्णयेन भविष्ये स्वदेशे निर्मित योद्धृविमानानां निर्माणे वर्धनं भविष्यति। मन्त्रिमण्डलस्य निर्णयानुसारं तेजस् मार्क 2 विमानं मिराज 200 जगुआर मिग 29 इत्येतेषां योद्धृविमानानां स्थाने सञ्चालितं भविष्यति। मन्त्रिमण्डलस्य निर्णयः पञ्चमवंशस्तरीयाणां गुप्त योद्धृविमानानां निर्माणं भविष्यति। तेजस् मार्क 2 इत्येतस्मै योद्धृविमानाय प्रतिरूप निर्माणार्थं परीक्षणार्थं प्रमाणनार्थं च अनुमतिः प्रदत्ता। एतस्मिन् प्रकल्पे 500 कोटि रूप्यकाणां धनराशिः प्रयुज्यते। विभिन्न योद्धृविमान क्षमताभिः समन्वितं भविष्यति। तेजस् विमानं GE 1440 इत्येतेन यन्त्रेण अपि समन्वितं भविष्यति। गुप्त योद्धृविमानं विमानेषु शस्त्राणां संग्रहणस्य अपि विशिष्ट व्यवस्था भविष्यति। दिल्ल्याः उपराज्यपालेन generation fighter aircraft, and it will definitely further the Atmanirbhar Bharat initiative in the domain of aircraft manufacturing. I would hasten to add here that in the view of the rapidly depleting strength of fighter squadrons of the Indian Air Force and phasing out of the MiG-21 aircraft in the coming years, it is essential that laid down timelines for the projects have to be strictly adhered to. Tejas Mark II will fill a critical capability void, and therefore it is very essential that all stakeholders should need to work in tandem to ensure timely induction of this aircraft into the Indian Air Force. दिल्ल्याः उपराज्यपालेन विनय कुमार सक्सेना इत्येतेन केजरीवाल प्रशासनम् आलोचितम्। उक्तं च यत् एक्साइज अर्थात् उत्पादन संबंधी नीतिषु विसंगतिं प्रदर्श्य तेन दिल्ल्याः जनानां कृते स्वकर्तव्यस्य पालनं कृतम्। उक्तं यत् अन्वेषणस्य प्रशंसनस्य अनन्तरं केजरीवाल प्रशासनेन उत्पादन संबंधी नीतिः स्थगिता। बांग्लादेशस्य प्रधानमन्त्री शेख हसीना अस्य मासस्य 5 दिनाङ्कतः 8 दिनाङ्कं यावत् राजकीय यात्रार्थं भारतं प्रति आगमिष्यति। विदेश मन्त्रालयस्य प्रवक्त्रा अरिन्दम बागची इत्यनेन तस्याः यात्रायाः सूचना प्रदत्ता। तेनोक्तं यत् प्रधानमन्त्री शेख हसीना राष्ट्रपतिना द्रौपदी मुर्मू इत्यनया अपि च उपराष्ट्रपतिना जगदीप धनखड़ इत्यनेन सह मेलिष्यति। सममेव सा प्रधानमन्त्रिणा नरेन्द्र मोदिना सह द्विपक्षीय परामर्शमपि करिष्यति। विदेशमन्त्री डॉक्टर जयशंकरः प्रधानमन्त्रिणा शेख हसीना इत्यनया सह मेलिष्यति। यात्रावधौ प्रधानमन्त्री शेख हसीना अजमेरं प्रति गमिष्यति इति संभाव्यते। Her Excellency Sheikh Hasina, Prime Minister of the People's Republic of Bangladesh, will pay a state visit to India from September 5 to September 8 this year. Prime Minister Sheikh Hasina last visited New Delhi in October 2019. During this visit, Prime Minister Sheikh Hasina will call on the Honorable President of India, Srimati Draupadi Murmu, and Honorable Vice President of India, Shri Jagdeep Dhankar. She will also hold bilateral consultations with Prime Minister Shri Narendra Modi. External Affairs Minister Dr. S. Jaishankar will call on the Prime Minister Sheikh Hasina during her visit. भारतं साम्प्रतं डिजिटल पेमेंट इत्येतस्मिन् क्षेत्रे विश्वस्य नेतृत्वं करोति तथा च नागरिकाणां जीवने सौविध्यार्थं प्रौद्योगिक्याः उपयोगस्य दिशायां प्रमुखदेशः अस्ति। देशस्य अस्याः उपलब्धेः सूचनां प्रदाय केन्द्रीय इलेक्ट्रॉनिक्स कौशल विकास उद्यमिता राज्यमन्त्री राजीव चन्द्रशेखरः उक्तवान् यत् लक्षाधिकाः भारतीयाः अनेन लाभान्विताः। तेन प्रधानमन्त्रिणः विकासनीतीनां प्रशंसा कृता। महिला बाल विकास मन्त्रालयेन ह्यः अशेषेऽपि देशे राष्ट्रिय पोषण मासस्य प्रारम्भः कृतः। अस्य वर्षस्य पोषण मासस्य उद्देश्यं विशेषतः ग्राम पञ्चायत्त माध्यमेन महिलानां स्वास्थ्य प्रकरणे अपि च बालकानां शिक्षा विषये जागरूकतायाः उत्पादनमस्ति। अस्मिन् अवधौ
पोषणस्य महत्त्वं प्रति जागरूकता प्रसारयितुम् अशेषेऽपि देशे अनेके कार्यक्रमाणाम् आयोजनं भविष्यति। पञ्चायत् स्तरे इदं जागरूकताभियानं प्रचलिष्यते। सममेव किशोरबालिकानां रक्ताल्पता परीक्षणार्थं स्वास्थ्य शिबिराणाम् आयोजनमपि भविष्यति। देशे सूच्यौषधप्रदानाभियानं जवीया गत्या प्रचलति। साम्प्रतं यावत् राष्ट्रव्यापी सूच्यौषधप्रदानाभियानान्तर्गतं 270,12,200 कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। ह्यः 18 लक्षाधिकानि एतानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। अवधेयमस्ति यत् देशे कोरोना संक्रमणात् विमोचनाय व्यापक सूच्यौषधाभियानस्य उच्चस्तरीया समीक्षा अनवरतं विधीयते। संयुक्त राष्ट्रस्य विशेषज्ञानाम् एकेन दलेन यूक्रेनस्य जापोरिज्जिया परमाणु संयन्त्रस्य निरीक्षणं कृतम्। यूक्रेनस्य राष्ट्रपतिः ज़ेलेन्स्की IAEA इत्येतस्य अभियानस्य प्रशंसां कृतवान्। तत्रैव रूसस्य विदेशमन्त्री सर्गेई लावरोव इत्येषः उक्तवान् यत् परमाणु संयन्त्रस्य सुरक्षितसञ्चालनार्थं मॉस्को कार्यरतः अस्ति। एशिया कप प्रतिस्पर्धा मालिकातः बांग्लादेशः बहिर्भूतः। श्रीलंका दलेन पराजितम्। अद्य हांगकांग पाकिस्तान दलयोर्मध्ये द्वन्द्वं भविष्यति। देशस्य प्रमुख बैडमिंटन क्रीडकः HS प्रणॉयः अद्य जापान ओपन प्रतिस्पर्धा मालिकायाः उपान्त्यचक्रे क्रीडिष्यति। चीनदेशस्य ताइपे के चाउ तिएन चेन इत्येतेन सह भविष्यति द्वन्द्वम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।